मम प्रियाः देशवासिनः नमस्कारः। विगते सप्ताहे वयम् एतादृशीम् एकाम् उपलब्धिम् अधिगतवन्तः यया वयं सर्वे गौरवान्विताः सञ्जाताः। भवन्तः श्रुतवन्तः स्युः यत् भारतं विगते सप्ताहे $400 बिलियन् इति अर्थात् 30 लक्षकोटिरूप्यकात्मकं निर्यातलक्ष्यम् अवाप्नोत्। प्रथमतया श्रवणेन एवं भासते यत् एतत् प्रकरणम् अर्थव्यवस्थया सम्बद्धम् अस्ति, परम् एतत्तु अर्थव्यवस्थातः अपि अधिकं भारतस्य सामर्थ्येन, भारतस्य क्षमतया च सम्बद्धं प्रकरणम्। कस्मिंश्चित् काले भारततः निर्यातस्य वस्तुजातस्य संख्या 100 बिलियन् इति शतकोटिमिता, कदाचित् 150 बिलियन् इति 150 कोटिमिता, कदाचित् तु 200 शतकोटिमिता अपि अवर्तत। अधुना भारतेन निर्याते $400 मिता संख्या अधिगता। एतस्य एकः अभिप्रायः एषः यत् विश्वे भारत निर्मितानां वस्तूनां पृच्छा वर्धमाना अस्ति। अपरः अभिप्रायः एषः यत् भारतस्य सप्लाई चेन् इति आपूर्तितन्त्रम् अनुदिनं दृढतरं जायते। अथ एतस्य कश्चन बृहन् सद्देशः अपि भवति। देशः विराट् पदक्षेपं तदा करोति यदा संकल्पाः स्वप्नेभ्यः बृहन्तो भवन्ति। यदा संकल्पेभ्यः अहोरात्रं शुचिप्रयासः भवति तदा ते संकल्पाः सिद्धाः अपि भवन्ति। भवन्तः पश्यन्तु, कस्याश्चित् व्यक्तेः जीवने अपि एतादृशम् एव भवति। यदा कस्यचित् संकल्पाः तदीयप्रयासेभ्यः, तदीयेभ्यः स्वप्नेभ्यः बृहन्तः भवन्ति तदा सफलता स्वयं तम् अनुसरति। सखायः देशस्य प्रत्येकं स्थानेभ्यः नूतनाः उत्पादाः विक्रयणाय विदेशं प्रेष्यन्ते। असमराज्यस्य हैलाकाण्डीस्थलस्य चर्मोत्पादाः सन्तु, उस्मानाबादस्य हस्तनिर्मितोत्पादाः वा, बीजापुरस्य फलानि शाकानि भवन्तु वा, उत चन्दौलीस्थानस्य कृष्णतण्डुलाः, सर्वोत्पादानां निर्यातः समेधितः। अधुना भवन्तः लद्दाखस्य विश्वप्रसिद्धम् एप्रिकोट् फलं दुबई नगर्यामपि प्राप्तुं शक्नुवन्ति। अथ च सऊदी अरब देशे तमिलनाडुतः प्रेषितानि कदलीफलानि अवाप्स्यन्ते। अधुना महत्वपूर्णः विषयः एषः यत् नित्यं नूतनाः उत्पादाः विनूतनेभ्यः देशेभ्यः प्रेष्यन्ते। यथा हिमाचले उत्तराखण्डे च उत्पादितानां मिलेट्स् इति खाद्यान्नानां प्रथमचक्रीयः उत्पादः डेन्मार्क् देशाय निर्यातितः। आन्ध्रप्रदेशस्य कृष्णा चित्तूर जनपदयोः बङ्गनपल्ली तथा च सुवर्णरेखा इत्याख्येयानि आम्राणि दक्षिण कोरिया देशाय निर्यातितानि। त्रिपुरातः स्वच्छपनसाः आकाशमार्गेण लण्डन् नगर्यै निर्यातिताः। तथा च प्रप्रथमतया नागालैण्ड राज्यस्य राजामरीचिकाः लण्डन् नगरं प्रति प्रेषिताः। एवं प्रकारेण भालिया इति प्रकार विशेषस्य गोधूमस्य प्रथमोत्पादः गुजराततः केनिया श्रीलंका देशाभ्यां निर्यातितः। अर्थात् अधुना भवन्तः यदा विदेशं गमिष्यन्ति तदा भारत निर्मितान् उत्पादान् पूर्वापेक्षया अधिकान् दृष्टिगोचरान् करिष्यन्ति। सखायः एषा सूचिः सुदीर्घा अस्ति। अथ च यावती दीर्घा एषा सूची अस्ति तावती एव बृहती भारत निर्मितेः शक्तिः अस्ति, तावानेव विराट् भारतस्य सामर्थ्यम् अस्ति। तथा च एतस्य सामर्थ्यस्य आधारभूताः सन्ति अस्माकं कृषकाः, शिल्पिनः, तन्तुवायाः, अभियन्तारः, लघूद्यमिनः, सूक्ष्मलघुमध्यमोद्योगक्षेत्राणि, विभिन्नक्षेत्रेषु कार्यनिरताः जनाः च। एते सर्वेपि अस्मदीयां यथार्थां शक्तिम् आवहन्ति। एतेषां परिश्रमेण एव $400 बिलियन् इति $400 मितस्य राशेः निर्यातलक्ष्यं प्रापितम्। अहं सुतरां प्रसन्नः अस्मि यत् भारतस्य जनानाम् एतत् सामर्थ्यम् अधुना विश्वस्य प्रतिकोणं नूतनेषु आपणेषु प्राप्नुवदस्ति। यदा प्रत्येकं भारतवासी स्थानीयोत्पादानां महिम्नः विषये मुखरतया भाषते तदा स्थानीयोत्पादस्य वैश्विकपटलप्रतिष्ठायाम् अधिकः कालः न अपेक्षते। आयां तु स्थानिकं वैश्विकं करवाम, तथा च अस्मदीयानाम् उत्पादानां प्रतिष्ठाम् इतोपि प्रवर्धयाम। सखायः
मन की बात इत्यस्य श्रोतारः एतत् ज्ञात्वा प्रसन्नताम् अनुभविष्यन्ति यत् गृहोत्पादस्तरे अपि अस्माकं लघुद्यमिनां सफलताः अस्मान् गर्वान्वितान् कुर्वन्ति। अद्य अस्माकं लघुद्यमिनः शासकीय क्रय गवर्नमेंट ई-मार्केट स्थानम् अर्थात् जेम माध्यमेन बृहतीं सहभागितां कुर्वन्तः सन्ति। प्रविधि माध्यमेन अत्र अत्यन्तं पारदर्शिनी व्यवस्था विकसिता। विगतैकवर्षे जेम पोर्टल माध्यमेन प्रशासनम् 1,00,00,000,000 वस्तूनि कृतवत्। देशस्य सर्वेभ्यः भागेभ्यः प्रायः सपादेकलक्षं लघु उद्यमीभिः लघ्वापणिकैः च स्वीयोत्पादाः साक्षात् प्रशासनाय विक्रीताः। कश्चन कालः आसीत् यदा बृहत् समवायाः एव प्रशासनाय विक्रेतुं शक्नुवन्ति स्म, परम् अधुना देशः परिवर्तमानः अस्ति, पुरातन्यः व्यवस्थाः अपि परिवर्तन्ते। अधुना कश्चन लघुतमः अपि आपणिकः जेम पोर्टल इत्यत्र प्रशासनाय स्वीयम् उत्पादं विक्रेतुं शक्नोति। एतदेव तु अस्ति नूतनं भारतम्। एतत् न केवलं बृहत् स्वप्नान् पश्यति, अपि तु तत् लक्ष्यप्राप्तये साहसमपि दर्शयति यत्र पूर्वं कश्चिदपि न प्राप्तः स्यात्। एतेन किल साहसबलेन वयं समेऽपि भारतीयाः मिलित्वा आत्मनिर्भर भारतस्य स्वप्नमपि अवश्यं पूर्णं करिष्यामः। मम प्रियाः देशवासिनः, अनतिचिरम् एव सम्पन्ने पद्मसम्मान समारोहे भवद्भिः बाबा शिवानन्दवर्यः अवश्यं दृष्टः स्यात्। 68-वर्षदेशीयस्य वृद्धस्य स्फूर्तिं दृष्ट्वा मामिव प्रत्येकं जनः आश्चर्यान्वितः स्यात्। अहम् अपश्यं पाक्ष्मनिमीलनकाले एव सः नन्दिमुद्रायां प्रणामम् आरभत। अहमपि बाबा शिवानन्दवर्यं नत्वा पुनः पुनः प्रणामं न्यवेदयम्। 68-वर्षमितम् आयुः, बाबा शिवानन्दस्य स्वास्थ्यानुकूलता च उभेपि अद्य देशे चर्चा विषयत्वेन स्तः। अहं जनसञ्चार माध्यमेषु बहूनां लोकानां टिप्पणीः अपश्यं यत् बाबा शिवानन्दः स्ववयसः चतुर्गुणित न्यूनवर्षदेशीयस्य कस्यचित् जनस्य अपेक्षया अधिकः स्वस्थः अस्ति। सत्यमेव, बाबा शिवानन्दस्य जीवनम् अस्मभ्यं प्रेरकम् अस्ति। अहं तस्य दीर्घायुषः कामनां करोमि। योगं प्रति तस्मिन् कश्चन अप्रतिमः उत्साहः अस्ति, तथा च सः अत्यन्तं स्वास्थ्ययुतं जीवनं जीवति। जीवेम शरदः शतम्। अस्माकं संस्कृतौ सर्वेभ्यः शतवर्षीयाय स्वस्थजीवनाय शुभकामनाः दीयन्ते। एप्रिल मासस्य 7 दिनाङ्के विश्व स्वास्थ्य दिवसः अस्माभिः आमान्यते। अद्यत्वे विश्वे स्वास्थ्य विषयमधिकृत्य भारतीय चिन्तनं प्रति रुचिः वर्धमाना अस्ति। भवतु नाम योगः, आयुर्वेदः वा। सद्यः एव भवद्भिः दृष्टं स्यात् यत् विगतसप्ताहे एव कतरदेशे योगकार्यक्रमः आयोजितः आसीत्। एतस्मिन् 14,100 देशानां नागरिकैः सहभागितां कृत्वा नूतनं विश्वकीर्तिमानं विरचितम्। एवं प्रकारेण एव आयुष उद्योगस्य विपणिः अपि निरन्तरं वर्धमाना अस्ति। 6 वर्षाणि पूर्वम् आयुर्वेद सम्बद्धानाम् औषधीनाम् आपणः प्रायः 22,000 कोटि रूप्यकात्मकः आसीत्। अद्य आयुष निर्मातृ उद्योगाः 40,000 कोटि रूप्यकात्मकाः जायमानाः सन्ति। अर्थात् एतस्मिन् क्षेत्रे सम्भावनाः सततं समेधमानाः प्रवर्तन्ते। स्टार्टअप्स् जगति अपि आयुष क्षेत्रम् आकर्षण विषयत्वेन प्रवर्धते। सखायः स्वास्थ्य क्षेत्रस्य अन्येषु स्टार्टअप्स् इति नूतनोद्योगेषु तु अहं पूर्वमपि अनेकवारं चर्चां कृतवान्, परम् एतस्मिन् वारम् आयुष स्टार्टअप्स् विषये भवद्भिः सह विशेषरूपेण चर्चां करिष्यामि। कश्चन नूतनः उद्योगः अस्ति कपिवा इति। एतस्य नाम्नि एव अस्य अर्थः समवेतः वर्तते। यत्र क इत्यस्य अभिप्रायः अस्ति कफः, पि इत्यनेन अभिप्रायः भवति पित्तं, वा इत्यनेन च अभिप्रायः अस्ति वातः। एषः नूतनः उद्योगः अस्माकं परम्परानुसारं स्वास्थ्याहारचर्यासु आधारितः वर्तते। कश्चन इतोपि एकः नूतनः उद्योगः निरोग स्ट्रीट् नामधेयः अपि। आयुर्वेद हेल्थ केयर इकोसिस्टम इति आयुर्वेद स्वास्थ्य परिशीलन पारिस्थितिकी तंत्रे अद्भुता संकल्पना अस्ति। एतस्य प्रविधि संचालित पटलं विश्वस्य आयुर्वेद चिकित्सकान् साक्षात् जनैः
सः योजयति। 50,000तः अधिकाः वैद्याः एतेन सम्बद्धाः सन्ति। एवं प्रकारेण आत्रेय इनोवेशन्स् इति कश्चन प्रविध्याधारितः स्वास्थ्यक्षेत्रीयः नूतनः उद्योगः अस्ति, यः सर्वविधकल्याणाय कार्यं कुरुते। इक्सोरियल इत्यनेन न केवलम् अश्वगन्धायाः उपयोगविषये जागरूकता प्रसारिता, अपि तु टॉप क्वालिटी प्रोडक्शन प्रोसेसेस् इति उच्चगुणान्वितायाम् उत्पादनप्रक्रियायामपि बृहन्मात्रायां निवेशः कृतः। क्योरवेद इत्यनेन औषधीनाम् आधुनिकानुसन्धानेन पारम्परिकज्ञानसङ्गमेन च समग्रजीवनाय डायटरी सप्लिमेण्ट्स् इति पूरकाहाराणां निर्माणं कृतमस्ति। सखायः, अधुना तु अहं कतिपयानि एव नामानि परिगणितवान्। एषा सूचिः अत्यन्तं दीर्घा अस्ति। एषा भारतस्य युवोद्यमीनां भारते निर्मीयमाणानां नूतनसम्भावनानां प्रतीकभूता अस्ति। स्वास्थ्यक्षेत्रीयेभ्यः नूतनोद्योगेभ्यः, विशिष्य आयुषसम्बद्धेभ्यः नूतनोद्योगेभ्यः मम आग्रहः अपि अस्ति। भवन्तः अन्तर्जाले यत्किमपि स्थानं निर्मान्ति, यामपि सामग्रीं निर्मान्ति, तत्सर्वं संयुक्तराष्ट्रेण स्वीकृतासु सर्वभाषासु अपि निर्मातुं यतन्ताम्। विश्वे बहवः तादृशाः देशाः सन्ति यत्र आङ्ग्लभाषा न तु अधिकांशतया व्यवह्रियते, न च अधिकैः अवगम्यते। एतादृशान् खलु देशान् अपि अवधाय भवन्तः स्वीयां विवरणसामग्रीं प्रचारयेयुः, प्रसारयेयुः च। अहं विश्वसिमि यत् भारतस्य आयुषनूतनोद्योगाः उत्कृष्टगुणान्वितैः उत्पादैः सह शीघ्रमेव विश्वे प्रसृताः भविष्यन्ति। सखायः, स्वास्थ्यस्य साक्षात् सम्बन्धः स्वच्छतया अपि भवति। मन की बात प्रसारणे वयं सर्वदा स्वच्छताभिमानिनां प्रयासान् अवश्यं सूचयामः। एतादृशः कश्चन स्वच्छताग्रही अस्ति चन्द्रकिशोर पाटिलवर्यः। एषः महाराष्ट्रस्य नासिके वसति। चन्द्रकिशोरवर्यस्य स्वच्छता सम्बद्धः सङ्कल्पः अत्यन्तं दृढः अस्ति। सः गोदावरी नदीं निकषा स्थित्वा सततं जनान् नद्याम् अवकरक्षेपणं न करणीयमिति प्रेरयति। एतादृशं कुर्वन्तं जनं सः अनुक्षणं निवारयति। एतस्मिन् कर्मणि चन्द्रकिशोरवर्यः स्वकीयम् अधिकांशसमयं यापयति। सायं यावत् तस्य पार्श्वे एतादृशवस्तूनां सञ्चयः जायते, यानि नद्यां क्षेपणाय जनाः आनयन्ति। चन्द्रकिशोरवर्यस्य एषः प्रयासः जागरूकतामपि वर्धयति, प्रेरणामपि ददाति। एवं प्रकारेण एकः इतोपि स्वच्छताग्रही अस्ति ओडिशायां पुरीतः राहुल महाराणा। राहुलः प्रत्येकं रविवासरे प्रातः पुर्यां तीर्थस्थलानि निकषा गच्छति। तत्र च प्लास्टिक् इति अवघट्टपदार्थयुतान् अवकरान् उत्थापयति। अद्यावधि सः 1,000 किलोग्रामयुतान् प्लास्टिक् अवकरान् स्वच्छीकृतवान्। पुरीतः राहुलः भवतु, नासिकतः चन्द्रकिशोरः वा, एते सर्वे अस्मभ्यं बहुविधं शिक्षयन्ति। नागरिकरूपेण वयं स्वकर्तव्यानि पालयेम। स्वच्छता भवतु, पोषणं वा भवतु, सूच्यौषधप्रदानं वा, एतैः सर्वैः प्रयासैः अपि स्वस्थतया जीवनाय सहायता लभ्यते। मम प्रियाः देशवासिनः, आगच्छन्तु साम्प्रतं केरलस्य मुपट्टम श्रीनारायणन् महाभागस्य विषये चर्चामः। तेन एका परियोजना आरब्धास्ति, यस्याः नाम पॉट्स फॉर वाटर ऑफ लाइफ इत्यस्ति। भवन्तः यदा अस्याः परियोजनायाः विषये ज्ञास्यन्ति तदा चिन्तयिष्यन्ति यदेषा तु विस्मयावहा खलु। सखायः, मुपट्टम श्रीनारायणन् महाभागः ग्रीष्मर्तौ पशुपक्षिभ्यः जलाभावः न भवतु इति कृत्वा मृत्तिकापात्राणाम् आबण्टनाभियानं सञ्चालयति। ग्रीष्मर्तौ असौ पशुपक्षिणां कृते जलाभावं दृष्ट्वा स्वयमपि व्याकुलो अजायत। तदा असौ अचिन्तयत् यत् कथं न स्वयमेव मृत्तिकापात्राबण्टनं कुर्यात्, येन अन्येभ्यः केवलं जलापूरणस्यैव दायित्वम् अवशिष्येत्। भवन्तः विस्मयम् अनुभविष्यन्ति यन्नारायणन् महाभागेन आबण्टितानां मृत्तिकापात्राणां संख्या साम्प्रतं 1,00,000 लक्षं स्पृशति। स्वीयाभियानस्य लक्षतमं मृत्तिकापात्रमसौ महात्मगान्धिना स्थापिताय साबरमती आश्रमाय समर्पयिष्यति। साम्प्रतं ग्रीष्मर्तुः समारभते, अतएव नारायणन् महाभागस्य कार्यम् अस्मान् अवश्यं प्रेरयिष्यति। वयं चेतस्मिन् निदाघकाले पशुपक्षिणां कृते मृत्तिकापात्राणां व्यवस्थां विधास्यामः।
सखायः अहं मन की बात श्रोतृभ्यः निवेदयामि यदस्माभिः स्वीय संकल्पाः सततं पुनरीक्षणीयाः। जलस्य प्रतिबिंदु संरक्षितुं यत्किमपि कर्तुं पारयामः तत् अवश्यम् एव आचरणीयम्। इतः परं जलस्य पुनश्चक्रणार्थमपि अर्थात् पुनः उपयोगार्थमपि तुल्यबलं विधेयमस्ति। गृहप्रयुक्तं यज्जलं पादपकुण्डिकासु उद्यानेषु वा प्रयोक्तुं शक्यते तदवश्यं पुनर्प्रयोज्यम्। अल्पायासेनैव भवन्तः स्वीयगृहेषु एतादृग्व्यवस्थाः कर्तुं पारयन्ति। रहीमदासः कतिपय शताब्द पूर्वमेव अवादीत यत् रहीमन पानी राखिए बिन पानी सब सून इति। जल संरक्षणस्य अस्मिन् कार्ये अहं बालानां पक्षतः अतीव आशान्वितोऽस्मि। यथा स्वच्छता अस्माकं बालैः आन्दोलनत्वेन अभ्युपगता तथैव एते जलयोद्ध्रिरूपेण जलसंरक्षणेऽपि सहायकाः भवितुम् अर्हन्ति। सखायः अस्माकं देशे जलसंरक्षणं जलस्रोतसां चाभिरक्षणं सुबहुकालात् समाजस्य स्वभावत्वेन अवर्तत। अहं प्रसन्नोऽस्मि यत् देशस्य नैकजनैः जलसंरक्षणं जीवनलक्ष्यत्वेन अङ्गीकृतम्। यथा चेन्नईतः वयस्य अरुण कृष्णमूर्ति महाभागा अस्ति, यो हि स्वीयक्षेत्रे तडागानां सरोवराणां च शोधनाभियानं सञ्चालयति। एतेन सार्धैकशताधिकानां तडाग सरोवराणां स्वच्छता दायित्वं निर्व्यूढं साफल्येन च सम्पादितम्। एवमेव महाराष्ट्रतः रोहन काळे महोदयः अस्ति। रोहनः व्यवसायतः मानव संसाधन विशेषज्ञः अस्ति। असौ महाराष्ट्रस्य शताधिकानां स्टेपवेल इति निःश्रेणिककूपानां संरक्षाभियानं सञ्चालयति। एतेषु कतिपयकूपास्तु अनेकशताब्दपूर्वतनाः अस्माकं च दायरूपाः वर्तन्ते। सिकंदराबादस्य बंसीलालपेटः एतादृशः एव निःश्रेणिककूपः अस्ति। वर्षाणाम् उपेक्षया एषः मृत्तिकावकरादिभिः आवृतः जातः, परम् अधुना जनसहयोगेन अस्य पुनर्जीवनाभियानम् आरब्धम्। सखायः अहं तद्राज्येन सम्बद्धोऽस्मि यत्र जलस्य अत्यभावः सदैव अवर्तत। गुजराते एते निःश्रेणिककूपाः वाव इति नाम्ना अभिज्ञायन्ते। गुजरात सदृशे राज्ये वाव इति वापीनां महद् योगदानं वर्तते। एतेषां कूपानां वापीनां च संरक्षणे जलमन्दिर योजनया महती भूमिका निर्व्यूढा। अखिल भारते अनेकाः वाप्यः पुनरुज्जीविताः। एतेन परिक्षेत्रेषु जलस्तराभिवर्धने साहाय्यं जातम्। एतादृशाभियानानि भवन्तः अपि स्थानीयस्तरे चालयितुं शक्नुवन्ति। अवरोधबन्धानां निर्माणं भवतु, वर्षा जल संरक्षणं वा भवेत्, एतादृक्कार्येषु वैयक्तिकप्रयासाः महत्त्वाधायिनः, सहैव सामूहिकायासाः अपि आवश्यकाः। यथा स्वतन्त्रतायाः अमृतमहोत्सवे अस्माकं देशस्य प्रत्येकं जनपदे न्यूनतमं 75 अमृतसरोवराः कारयितुं शक्यन्ते। पुरातनसरोवराणां समुद्धारः कर्तुं शक्यते, कतिपय नवसरोवराश्च कारयितुं शक्यन्ते। अहं विश्वस्तोऽस्मि यत् भवन्तः अस्यां दिशायां किञ्चित् प्रयासम् अवश्यं विधास्यन्ति। मम प्रियाः देशवासिनः, मन की बात कार्यक्रमस्य अन्यदपि सौन्दर्यमस्ति यत् भवतां सन्देशाः अहं बहुभाषासु भाषितभाषासु च अवाप्नोमि। केचन जनाः माई गोव इत्यस्य माध्यमेन ध्वन्यङ्कितसन्देशान् अपि प्रेषयन्ति। भारतस्य संस्कृतिः, अस्माकं भाषाः, उपभाषाः, जीवनशैली, अन्नपानादीनां विस्तरः, वैविध्यं च अस्माकं महच्छक्तित्वेन विद्यते। पूर्वतः पश्चिमं यावत् उत्तरतश्च दक्षिणपर्यन्तम् एतदेव वैविध्यं भारतं संयोजयति, एक भारतं श्रेष्ठ भारतं च संभावयति। एतस्मिन्नपि अस्माकम् ऐतिहासिकस्थलानां पौराणिकगाथानां च प्रभूतं योगदानं भवति। भवन्तः चिन्तयन्तः स्युः यदहम् एतच्चर्चाम् अधुना किमर्थं करोमि। एतस्य कारणं माधवपुरमेलकम् अस्ति। माधवपुरमेलकं कुत्र भवति, किमर्थं भवति, कथं चैतत् भारतस्य वैविध्येन सम्बद्धम् इत्येतेषाम् अभिज्ञानं मन की बात श्रोतृभ्यः अतीव रुचिकरं भविष्यति। सखायः माधवपुरमेलकं गुजरातस्य पोरबन्दरे समुद्रं निकषा माधवपुर ग्रामे आयोज्यते। परम् एतस्य भारतस्य पूर्वीय भागेनापि सम्बन्धः युज्यते। भवन्तः चिन्तयन्तः स्युः यदेतत् कथं सम्भाव्यते।
अस्योत्तरम् उत्तरीयायां पौराणिककथायाम् उपलभ्यते। कथ्यते यत् सहस्राधिकवर्षपूर्वं भगवतः श्रीकृष्णस्य विवाहः पूर्वोत्तरस्य राजकुमार्या रुक्मण्या सम्पन्नः। एषः विवाहः पोरबन्दरस्य माधवपुरे सम्पन्नः आसीत्। तस्यैव विवाहस्य प्रतीकरूपेण अद्यापि तत्र माधवपुरमेलकम् आयोज्यते। पूर्वपश्चिमयोः एषः गहनसम्बन्धः अस्माकं दायः अस्ति। समयान्तरालेन जनानां च प्रयासेन माधवपुरमेलके नवीनपरम्पराः आरभन्ते। अस्माकं परम्परायां कन्यापक्षीयाः घराति शब्देन आकार्यन्ते। अस्मिंश्च मेलके अधुना पूर्वोत्तरतः अनेके घराति जनाः अपि आगच्छन्ति। एक सप्ताहात्मके माधवपुर मेलके पूर्वोत्तर क्षेत्रस्य राज्येभ्यः कलाकाराः हस्तशिल्पिनः च प्राप्नुवन्ति, येन अस्य मेलकस्य शोभा उत्कृष्टा जायते। सप्ताहं यावत् भारतस्य पूर्वपश्चिमयोः संस्कृत्योः मेलकं माधवपुर मेलकम् एक भारत श्रेष्ठ भारत इत्यस्य उत्कृष्ट प्रतिमानं भवति। ममाग्रहः अस्ति यत् भवन्तः अपि अस्य मेलकस्य विषये पठन्तु, जानन्तु च। मम प्रियाः देशवासिनः, देशे स्वतन्त्रतायाः अमृतमहोत्सवः अधुना जनसहयोगस्य नूतनं प्रतिमानमस्ति। कतिपयदिनपूर्वं 23 दिनाङ्के हुतात्मदिवसे देशस्य विभिन्नकोणेषु अनेके समारोहाः आयोजिताः। देशेन स्वीय स्वातन्त्र्यनायकाः नायिकाश्च श्रद्धया स्मृताः। अस्मिन्नेव दिवसे मया कोलकातायाः विक्टोरिया मेमोरियल स्थले विप्लवी भारतवीथ्याः लोकार्पणस्य अवसरः अधिगतः। भारतस्य वीर क्रान्तिकारिभ्यः श्रद्धाञ्जलि समर्पणार्थम् एषा विशिष्टा वीथिः अस्ति। यदि अवसरः स्यात् तर्हि भवन्तः अपि अस्याः दर्शनार्थम् अवश्यं गच्छन्तु। सखायः, एप्रिल मासे वयं महापुरुषद्वयस्य जयन्तीमपि आयोजयिष्यामः। द्वाभ्यामेव भारतीय समाजे स्वीयः गहनः प्रभावः आपादितः। एतद् विभूतिद्वयं महात्मा फुले बाबा साहब अम्बेडकरश्च स्तः। महात्मा फुले महाभागस्य जयन्ती 11 दिनाङ्के, बाबा साहब अम्बेडकरस्य च 14 दिनाङ्के मन्येते। द्वावेव महापुरुषौ भेदभावम् असमानतां च विरुध्य महच्छङ्घर्षं कृतवन्तौ। महात्मा फुले तस्मिन् काले पुत्रीणां कृते विद्यालयान् स्थापितवान्। कन्याघातं विरुध्य च आह्वानं कृतवान्। तेन जलसङ्कटम् अपाकर्तुमपि अभियानानि सञ्चालितानि। सखायाः फुले महात्मना साकं सावित्रीबाई फुले महाभागायाः चर्चापि अपरिहार्या अस्ति। सावित्रीबाई फुले अनेकासां सामाजिक संस्थानां स्थापने महद्भूमिकां निरवहत्। शिक्षिका समाज परिष्कारिका रूपेण असौ समाजं जागृतम् उत्साहितं च अकरोत्। द्वाभ्यां सम्भूय सत्यशोधक समाजस्य स्थापनं सम्पादितं। जनानां शक्तीकरणस्य प्रयासाः आचरिताः। बाबा साहब अम्बेडकरस्य कार्येषु अपि महात्मा फुले महाभागस्य प्रभावः स्पष्टतः परिलक्ष्यते। असौ कथयति स्म यत् कस्यचिदपि समाजस्य विकासाकलनं तत्र महिलानां स्थितिम् आलक्ष्य कर्तुं पार्यते। महात्मा फुले, सावित्रीबाई फुले, बाबा साहब अम्बेडकर महोदयानां जीवनेन उत्प्रेरणं स्वीकुर्वन् अहं सर्वानेव मातृपितृभिभावकान् आकारयामि यत् ते स्वीयपुत्रीः अवश्यं पाठयन्तु। पुत्रीणां विद्यालयेषु प्रवेशं जवयितुं कतिपयदिनपूर्वमेव कन्याशिक्षा प्रवेशोत्सवः आरब्धः। यासां पुत्रीणां शिक्षा केनापि कारणेन बाधिता अस्ति तासां विद्यालयेषु पुनः प्रवेशार्थं ध्यानाकर्षणं क्रियते। सखायः, सर्वेषां कृते सौभाग्यास्पदमस्ति यदस्माभिः बाबा साहेब वर्येण सम्बद्धानां पञ्चतीर्थानां कृते कार्यसम्पादनस्य अवसरः उपलब्धः। तस्य महूस्थितं जन्मस्थानं भवेत् मुम्बईस्था चैत्यभूमिः वा, लण्डनस्थं तस्य गृहं स्यात् नागपुरस्य दीक्षाभूमिर्वा, देहल्यां बाबा साहबस्य महापरिनिर्वाणस्थलं वा स्यात्। मया सर्वेषां स्थानानां दर्शनस्य सौभाग्यम् अवाप्तम्। अहं मन की बात कार्यक्रमस्य श्रोतॄन् आह्वयामि यत् ते महात्मा फुले, सावित्रीबाई फुले, बाबा साहब अम्बेडकरैः सम्बद्धस्थलानां दर्शनम् अवश्यं कुर्वन्तु। तत्र भवन्तः बहुविधं ज्ञानाधिगमनं कर्तुम् अर्हन्ति। मम प्रियाः देशवासिनः, मन की बात प्रसारणस्य अस्मिन् क्रमेऽपि वयम् अनेकविधविषयान् चर्चितवन्तः।
आगामिनी मासे बहूनि पर्वदिनानि उत्सवाः च आगन्तारः। केषाञ्चन दिनानाम् अनन्तरमेव चैत्र नवरात्र पर्व आरब्धा। नवरात्र पर्वणि वयं व्रतोपवासम् आचरामः, शक्तेः साधनां कुर्मः, शक्तेः पूजां विदधामः। अर्थात् अस्मदीयाः परम्पराः अस्मान् उल्लासमपि शिक्षयन्ति, संयमम् अपि उपदिशन्ति। संयमः तपः चापि अस्माकं कृते पर्व एव स्तः। अतएव नवरात्र पर्व सर्वदेव अस्माकं सर्वेषां कृते अतितरां विशेषतावाहकं वर्तते। नवरात्रस्य प्रथमे एव दिने गुडीपड़वा पर्व अपि अस्ति। एप्रिल मासे एव ईस्टर अपि आयाति। रमजानस्य पवित्र दिनानि अपि आरभन्ते। वयं सर्वेपि सम्भूय स्वीयानि पर्वाणि आमन्येरन् भारतस्य विविधताम् इतः परमपि दृढतरां करवाम। सर्वेषाम् इयमेव कामना वर्तते। अस्मिन् क्रमे मन की बात कार्यक्रमे एतावदेव। आगामिनि मासे अभिनवान् विषयान् आदाय भवतः पुनः मेलिष्यामि। भूरिशो धन्यवादाः।